प्रपदे चक्षु श्रोत्रं प्रपदे वागोजः सहोदो मयि प्राणपानो जन्मे चित्रं चक्षुर्हृदयश्रवणसो वाचित्रिणं बृहस्पतिर्मे तद्ददातु सन्नो भवतु भुवनस्य दस्पतिः भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नक्षत्रः भुवदूति सदा वृतः सखा कया सशिष्टया वृतः कस्वा सत्यो मदानामको इष्टो मत्सदन्नसः क्रीडाचिदारुजे वसो अभिगुणः सखीनामविता चरित्र्याम् शशाम्भवासुतिः कया कन्न उदया विभ्रमन्दसि बृहन्न कया स्तोत्रिभ्यः भर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चचस्वरे सन्नो मित्रः संवरुणः सन्नो भवत्यर्जमा सन्नो इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नपतु सूर्यः सन्नः कणिकदेवः पर्जन्यो अविवर्गतु आहानि सम्भवन्तु नः शकुराग्निः प्रतिरीयताम् सन्न इन्द्राग्नि भवतामहोभिः सन्न इन्द्रावरुणराभ्य नन्न इन्द्राभुवनावाजसातो समिन्द्रा सोमाय सुविदाय सञ्जोः सन्नो देवीरविश्रय आपो भवन्तु वेदय सञ्जोरविश्रवन्तु नः शोना पृथिवीनो भवानिक्षराधिवेशनि जजानः शर्म सप्रदा आपो हिष्ठामयो भुवस्तान ऊर्जे तदातनः महीरणाय चक्षसि जो वः शिवतमो रसस्तस्य वाजयेनः उषरीरिवमातरः तस्मा अरङ्गमामवोजस्य चयाय जिन्वः आपो जनयताचनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते त्रिगुंहमामित्रशमा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्य चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते त्रिगुंहमाजोक्ते सन्दृशिव्या संजोक्ते सन्दृशिव्या सम्म नमस्ते हरसे शोचिगे नमस्ते अस्वर्चिगे अन्यास्ते असमन्तमन्तु हेतयः पावको अस्मभ्यः शिवो भव नमस्ते असुविदुते नमस्ते सन इत्नवे नमस्ते भगवन् सुतः स्वाहा समीहसे जतो यतः समीहसे ततो नो अभयं कुर शन्नः कुर प्रजाभ्यो भयन्नः पशुभ्यः शुभेन आप औषधयः सन्तु दुर्निद्रियास्तस्मै सन्तु जोष्मान् दृष्टिजञ्च वयं जिह्मः तच्चक्षुदेवहितं पुरुषाचक्रमचरदः वसेम शरदः शतं जीवेम शरदः शतं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाश्याम शरदः शतं भूयश्च शरदः शतात्मा षण्विकयो महाध्रुवो राहुर्नमः ग्रहः ज्योतिषं च प्रवर्धन्ते राहुः शान्तिं ददातु मे।